ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां सुषुहितां गुरुवेदर्कसङ्ग्रहदीपिकां वन्दे गुरुं शुभं साम्बं दक्षिणामूर्तिमभ्यं यद्वन्दनेन मुन्दोऽपि विन्देत् गुरुसमानताम्। पूर्वतन पाठे किं जातं, पृथिवी ग्रन्थस्य दीपिकानुसारेण पाठः समाप्तः। तस्यैव इदानीं व्याख्यानं पठामः। गन्धप्रतीतेरिति नाम ननु जलादावपि गन्धप्रतीतेरव्यतिव्याप्तिरिति चेत् गन्धवती पृथिवी इत्यस्य सुरभिजलमित्यादि प्रतीतेः सुरभिजलम् इति प्रतीतेरित्यर्थः। गन्धप्रतीतेः नाम कुत्र जले गन्धप्रतीतेः कीदृशी इति स्यात् सा प्रतीतिः सुरभिजलमिति प्रतीतिः इति उच्यते। पृथिवीगन्धस्यैव इति चेत् तत्र समाधानं किमुक्तम्? अन्वयव्यतिरेकाभ्यां पृथिवीगन्धस्यैव तत्र भानाङ्गीकारात् इति उच्यते। पृथिवीगन्धस्य तत्र भानं नाम पृथिवीगन्धस्य जले भानाङ्गीकारात् इति उच्यते। तर्हि पृथिवीगन्धः जले कथं भाति नाम तस्य कथं वा तेन सह सम्बन्धः इति चेत् तत्र उच्यते स्वाश्रय संयुक्त संबंधेनेत्यर्थः। स्वशब्देन गन्धस्य ग्रहणं स्वाश्रया पृथिवी पृथिवी संयुक्तं जलम् संयोग संबंधः द्रव्ययोरेव भवति इत्यतः पृथिव्याः जलस्य च संबंधः कः इत्युक्तौ संयोगः। जले पृथिव्यां गन्धः केन संबंधेन विद्यते? गुणगुणिनोः समवाय संबंधः इत्यतः समवायः अनयोः। तथा च गन्धः समवाय संबंधेन पृथिव्यां विद्यमानं सत् तत्संयुक्त जलेन सह अपि अस्तीव भाति इति उच्यते। तथा च पृथिव्याः जलेन सह संबंधः संयोगः। अतः स्वाश्रय संयुक्तत्वं नाम स्वं गन्धः स्वाश्रयः पृथिवी तत्संयुक्तत्वम् इदं जले अस्ति इत्यतः जले सौरभस्य प्रतीतिर्भवति। सुरभिजलम् इति प्रतीतिः एवं रीत्या तत्र भवति। अतः गन्धवती पृथिवी इत्यस्य पृथिव्याः लक्षणं केन सम्बन्धेन अभिप्रेतम् इत्युक्तौ समवाय संबंधेन अभिप्रेतम् अस्ति, न तु परंपरा संबंधेन। यदि परंपरा संबंधेन लक्षणम् उच्यते तथा तर्हि सर्वत्र बहुत्र अतिव्याप्तिर्भवति, निष्कृष्टमेकं लक्षणं वक्तुं नैव शक्यते। अतः प्रकृते लक्षण घटकः सम्बन्धः समवायः इति अनेन ज्ञायते। पृथिवीगन्धस्यैव स्वाश्रय संयुक्त संबंधेन तत्र जलादौ इति तत्र भानाङ्गीकारात् नाम जलादौ भानं केन संबंधेन अङ्गीक्रियते? स्वाश्रय संयुक्तत्व रूप परंपरा संबंधेन अङ्गीक्रियते, न तु समवाय रूप साक्षात् संबंधेन इति तत्र आशयः। संयुक्तेन तत्र जल यथाश्रुतग्राही शङ्कते पुनः नन्दिति तदेव। इदानीं पुस्तकस्य पूर्वग्रन्थस्य दर्शने सति ननु कालस्य सर्वाधारतया इति शंका एव नोदीयात् खलु इति भवेत्। यतः यावता गन्धसमानाधिकरणद्रव्यत्वापरजातिमत्वम् अथवा समवायसम्बन्धेन द्रव्य गन्धवत्वम् इत्यादिकम् उक्तं, तर्हि तेनैव तत्र किं गन्धः काले नास्ति इति ज्ञायते खलु अनेन सम्बन्धेन। तर्हि काले अतिव्याप्तिः इति आशंका एव न संगच्छते इति भाति। अतः तत्र उच्यते किं कालस्य सर्वाधारतया सर्वेषां लक्षणानां काले अतिव्याप्तिः इति शंका कीदृशावस्थायाम् इत्युक्तौ यथाश्रुत मूलमादाय नाम गन्धवती पृथिवी शीतस्पर्शवत्य आपः उष्णस्पर्शवज्जल तेजः इति
यथाश्रुतमूलम् अनुसृत्य तत्र शङ्का भवति केन सम्बन्धेन इति न तत्र ज्ञायते खलु। अतः कालस्तु सर्वाधारः भवति कालिकसम्बन्धेन इत्यतः कालिकसम्बन्धेन गन्धवत्वं काले उष्णस्पर्शवत्वम् अपि इत्येवं रूपेण सर्वेषां लक्षणानां काले अतिव्याप्तिः इति शङ्का इति उच्यते। अत एव यथाश्रुतग्राही शङ्कते नन्दिति। तर्हि तस्य वारणं कथं क्रियते? सर्वाधारता प्रयोजक भिन्न संबंधेन लक्षणसत्त्वस्य विवक्षितत्वात् अनुगतरूपेण लक्षणता घटक संबंधान् निवेश्य कालादावति व्याप्तिं वारयति। अनुगतरूपेण वस्तुतः अत्र कथम् अनुगमः कृतः इत्युक्तौ नाम केन संबंधेन सर्वेषां लक्षणानाम् अतिव्याप्तिः इति शङ्का। तर्हि सर्वेषां लक्षणानाम् अतिव्याप्तिशङ्कायाः निरासः एकेन सम्बन्धेन इति वक्तुं नैव शक्यते खलु। यदि समवायसम्बन्धः इत्युच्यते तर्हि अन्येन सम्बन्धेन यदा लक्षणम् अभिप्रेतं स्यात् तर्हि तस्य ग्रहणमत्र नैव शक्येत। अतः सर्वेषामपि लक्षणानां केन सम्बन्धेन निवेशनम् इत्युक्तौ कालिक अतिरिक्तसम्बन्धेन इति यदा उच्यते तर्हि कालिक अतिरिक्तत्वम् इति अथवा कालिक संबंध भिन्नत्वम् इति अयं धर्मः समवाये वा भवतु स्वरूप संबंधे वा भवतु यत्र क्वापि वा भवति कालिक संबंध अतिरिक्त संबंधेषु सर्वत्रापि सर्वाधारता प्रयोजक भिन्न संबंधत्वम् अस्ति। अतः तेन रूपेण तेषां सर्वेषां संबंधानाम् अनुगमः कृतः इति अत्र उच्यते। अनुगत रूपेण लक्षणता घटक संबंधान् निवेश्य लक्षण घटकता संबंधः नाम केन संबंधेन लक्षणं लक्ष्ये विद्यते सः संबंधः लक्षणता घटक संबंधः। गंधवती पृथिवी इत्यत्र गंधवत्वं येन संबंधेन विवक्षितं स संबंधः लक्षणता घटक संबंधः। तर्हि तस्यापि सर्वाधारता प्रयोजक भिन्नत्वं भिन्न संबंधत्वम् अस्ति। इत्यतः अनुगत रूपेण अत्र सर्वेषां संबंधानां निवेशनं कृतम् इति उच्यते। सर्वाधारते इति वस्तुतस्तु समवायादीनां समवायत्वादिनैव संसर्गतया तेनैव रूपेण तत्तत् संबन्धस्य तत्तल्लक्षणघटकत्वं बोध्यम्। यदा वस्तुतस्तु इति उच्यते तदा तु तत्र किञ्चित् तत्त्वम् उच्यते। अत्र भवता उक्तं यत् सर्वाधारता प्रयोजक भिन्न संबंधेन इत्युक्तौ ये केचन संबंधाः संभवन्ति लक्षणता घटकत्वेन तेषां सर्वेषां संबंधानां कालिक सर्वाधारता प्रयोजक भिन्नत्वम् इत्यनेन रूपेण अनुगमः कृतः इति आपाततः उक्तं। किन्तु इदं सम्यक् नास्ति। किमर्थम् इत्युक्तौ समवाय संबंधस्य नाम गंधवती पृथिवी इत्यत्रैव स्वीकुर्मः। समवाय संबंधस्य केन संबंधेन नाम केन रूपेण संबंधस्यापि रूपं विद्यते। यथा घटस्य घटत्वेन निवेशः गंधस्य गंधत्वेनैव निवेशः न तु गुणत्वेन इत्युच्यते खलु। गंधवती पृथिवी इत्यत्र गंधः केन रूपेण लक्षणत्वेन अभिप्रेतं गंधत्वेनैव रूपेण न तु गुणत्वेन रूपेण। यदि गुणत्वेन रूपेण इत्युच्यते तदा गुणवती पृथिवी इति तस्य अर्थः पर्यवस्यति। गुणवत्वम् इति इदं पृथिव्याः लक्षणं न भवितुम् अर्हति। जलादावपि यः कश्चित् गुणः विद्यते एव इत्यतः तत्र केन रूपेण गन्धत्वेनैव रूपेण गन्धस्य लक्षणत्वम्। तद्वदेव गन्धवत्वं केन संबन्धेन इत्युक्तौ समवाय संबन्धेन इति अस्ति सम्यक्। किन्तु समवाय संबन्धः अपि केन रूपेण किं समवायत्वेनैव रूपेण अभिप्रेतम् उत कालिक किं सर्वाधारता प्रयोजक भिन्न संबंधत्वेन। यथा समवाय संबंधे समवायत्वम् इति धर्मः विद्यते तद्वत् सर्वाधारता प्रयोजक भिन्न संबंधत्वमपि विद्यते। तर्हि केन रूपेण समवाय संबंधस्य लक्षण घटकता इति चेत् तत्र न तु नाम तत्र समवायत्वेनैव रूपेण इति वक्तव्यं न तु सर्वाधारता प्रयोजक भिन्न संबंधत्वेन रूपेण समवाय संबंधस्य तत्र लक्षण घटकत्वम्। किमर्थम् इत्युक्तौ तेन रूपेण
संबंधस्य अनुगमः संभवेन् नाम, किन्तु तेन रूपेण कदापि संबंधस्य निवेशः नैव क्रियते। सः साधारणः धर्मः सर्वत्र समवाये एव न, संयोगेऽपि अयं धर्मः विद्यते, स्वरूपसम्बन्धेऽपि अयं धर्मः विद्यते। तर्हि केन सम्बन्धेन गन्धवत्वम् अभिप्रेतम् इत्युक्तौ तत्र निश्चित्य वक्तुं नैव शक्यते खलु। तर्हि यदि संयोगः अथवा संयोगश्चेत् असम्भवः दोषः। किमर्थं? द्रव्ययोरेव संयोगः। गन्धः कदापि संयोगसम्बन्धेन कुत्रापि न भवति, पृथिव्यामेव न, अन्यत्र क्वापि वा भवति। किमर्थं? गन्धः गुणः अस्ति, द्रव्ययोरेव संयोगः इत्यतः तत्र अवश्यं समवायत्वेनैव रूपेण समवायसम्बन्धस्य निवेशः इति वक्तव्यम्। अतः तदेव अत्र प्रकृते उच्यते। वस्तुतस्तु समवायादीनां समवायत्वादि नैव संसर्गतया तेनैव रूपेण तत्तत्सम्बन्धस्य तत्तल्लक्षणघटकत्वं बोध्यम्। तर्हि मूले या शङ्का कृता, ननु सा कालस्य सर्वाधारतया सर्वेषां लक्षणानां काले अतिव्याप्तिरिति, तस्याः समाधानं किं भवति इत्युक्तौ तथा न, अस्मिन् लक्षणे अन्येनैव रूपेण अस्य सम्बन्धस्य लक्षणघटकता इति। नाम गन्धवती पृथिवी इत्यत्र समवायत्वेन रूपेण समवायसम्बन्धेन समवायसम्बन्धस्य निवेशः, तेन तस्यैव सम्बन्धस्य लक्षणघटकत्वम् इति एवं रूपेण प्रत्येकं तत्तल्लक्षणे तत्तल्लक्षणघटकता सम्बन्धः तेनैव रूपेण भवति इति निश्चित्य वक्तव्यम्। न तु अतः तेन काले अतिव्याप्तिर्बाध्यते इति तस्य शङ्कायाः समाधानम् एवं रूपेण वक्तव्यम् इति उच्यते। वस्तुतस्तु समवायादीनां समवायत्वादिनैव संसर्गतया तेनैव रूपेण तत्तत्सम्बन्धस्य तत्तल्लक्षणघटकत्वं बोध्यं जातम्। इदानीं पृथिवीं विभजते साद्विविधेति इत्युक्तं खलु। तत्र नित्यपृथिवीत्वादिरूप लक्षणघटं घटकं लक्षणगतं नित्यत्वादिकं दर्शयेत् नित्यत्वं किमिति जातं। पुनस्त्रिविधा इत्यत्र अत्र पुनस्त्रिविधा इत्यत्र किं सर्वस्याः अपि पृथिव्याः त्रैविध्यं पुनरुच्यते उत नित्यायाः पृथिव्याः उच्यते, अनित्यायाः वा पृथिव्याः त्रैविध्यमुच्यते इति विचारः सम्भवति खलु। तर्हि तत्र उच्यते प्रकारान्तरेणेति इति, प्रकारान्तरेण विभजते पुनरिति इति दीपिकायाम् उक्तमस्ति। किमर्थम् एवमुच्यते इत्युक्तौ पृथिवीमित्यनुषज्यते, नाम प्रकारान्तरेण पृथिवीं विभजते पुनरिति इति। अत्र नित्यपृथिव्याः शरीरेन्द्रियभिन्नरूप विषयलक्षणाक्रान्तत्वेन विषयान्तर्गतत्वम् इति पृथिव्याः त्रिविधत्वम्। अत एव मूले पुनस्त्रिविधेत्युक्तिः सङ्गच्छते इति ध्येयं। नाम नित्यपृथिव्याः त्रैविध्यमिति नैव सङ्गच्छते। किमर्थं? शरीर इन्द्रिय विषयभेदादिति अग्रे उच्यते। शरीरं वा इन्द्रियं वा अनित्यमेव भवति, नित्यं नैव भवति। अतः अनन्तरं विषयत्वं नाम किम् इत्युक्तौ अग्रे उक्तं शरीरेन्द्रियभिन्नो विषयः इति अग्रे उक्तमस्ति दीपिकायां। तर्हि नित्या पृथिवी कुत्र अन्तर्भवति? विषये अन्तर्भवति। तर्हि यदि विषये अन्तर्भवति चेत् नित्यायाः एव पृथिव्याः अथवा अनित्यायाः एव पृथिव्याः त्रैविध्यकथनम् इति वक्तुं नैव शक्यते। नित्यायाः एव पृथिव्याश्चेत् शरीर इन्द्रियत्वं नैव सङ्गच्छते। अनित्यायाः एव पृथिव्यायाः त्रैविध्यं शरीरेन्द्रिय विषयभेदादित्यपि वक्तुं न शक्यते। किमर्थं? नित्या पृथिवी विषयरूपा अस्ति। अतः केवलायाः नित्यायाः वा केवलायाः अनित्यायाः वा पृथिव्याः त्रैविध्यम् इति वक्तुं नैव शक्यते। अतः पुनस्त्रिविधा इत्यनेन सर्वस्याः अपि पृथिव्यायाः त्रिविधत्वकथनम् उच्यते इति अत्र अवगन्तव्यम्। अत्रैव न, अग्रे सर्वत्रापि इति अस्ति। केचित्तु
अत एव मूले पुनस्त्रिविधे इत्युक्तिः सङ्गच्छति। अतः पुनः इति पुनश्शब्देन किमुच्यते इत्युक्तौ सर्वस्याः अपि पृथिव्याः इति ज्ञायते इति उच्यते। केचित्तु अनित्यपृथिव्यायाः अतिपृथिव्याः एव त्रैविध्यं दर्शयन्ति इति। नाम केचन किं वदन्ति इत्युक्तौ पुनस्त्रिविधा इत्यस्य अनित्या पृथिवी त्रिविधा शरीरेन्द्रिय विषय भेदात्। वस्तुगत्या अत एव केचित्तु इत्यनेन उक्तमित्यत एव अत्र अस्मिन् पक्षे अस्वारस्यमस्ति इति ज्ञायते। किमर्थं? यथोक्तरीत्या नित्या पृथिवी विषय अंतर्भवति खलु। अतः अनित्यायाः एव पृथिव्याः त्रैविध्यं त्रैविध्यम् इति वक्तुं नैव शक्यते इत्यनेनैव ज्ञायते। अतः एव केचित्तु इति यदा भवति तत्र प्रायः सः पक्षः ग्रन्थकर्तुः नाम तथा नैव रोचते इति ज्ञायते अनेनैव जातम्। तदनन्तरं शरीर इन्द्रिय विषय भेदादित्यत्र उद्देशक्रमानुसारेण प्रथमं शरीरलक्षणमाह। उद्देशक्रमः शरीरेन्द्रिय विषय भेदादित्यत्र प्रथमं शरीरस्य उच्चारणं जातमित्यतः उद्देशक्रमे प्रथमं प्रविष्टम् अस्ति शरीरम् इत्यतः शरीरस्य लक्षणम् उच्यते आत्मनो भोगायतनं शरीरम् इति। आयतनं नाम किम्? अवच्छेदकं तथा च मिलितं यादृशलक्षणं सम्पन्नं तादृशमाह यदवच्छिन्नेति। यदवच्छिन्नात्मनि भोगो जायते तद्भोगायतनम् इति। तर्हि तस्य विवरणं दीयते सुख दुःख साक्षात्कारावच्छेदकमिति यावत्। नाम सुख दुःख साक्षात्कारावच्छेदकम् इति यावत् ग्रन्थेन यः अर्थः विज्ञायते सः अर्थः भवति कस्य इत्युक्तौ भोगायतनम् इति शब्दस्य अयमर्थः। सुख दुःख साक्षात्कार अवच्छेदकम् इति भोगायतनम् इत्यस्य अर्थः पर्यवस्यति इति ज्ञायते। अत्र अन्त्यावयवित्वे सति इति विशेषणं देयं। नाम शरीरलक्षणं किमिति जातं? सुखदुःख साक्षात्कार अवच्छेदकम् अवच्छेदकत्वम् अथवा अवच्छेदकत्वं लक्षणमिति वक्तुं शक्यते। तत्र वस्तुगत्या तर्हि अवयवे नाम शरीरस्य अवयवः हस्तः अस्ति खलु। हस्तस्यापि इदानीं सुखदुःख साक्षात्कार अवच्छेदकत्वम् अस्ति वा न वा? हस्ते वेदना हस्ते सुखम् इति उच्यते। तर्हि शरीरलक्षणस्य हस्ते अतिव्याप्ति। हस्तस्य शरीरत्वं नेष्यते कदापि, तद् अवयवः इत्यतः तर्हि किं जातं? हस्ते शरीरलक्षणस्य अतिव्याप्ति। यदि केवलं भोगायतनम् अथवा सुख दुःख साक्षात्कार आवच्छेदकत्वम् इति शरीरस्य लक्षणम् उच्यते तर्हि शरीरस्य अवयवेषु हस्तादिष्वतिव्याप्तिः। अतः अन्त्यावयवित्वे सति अन्त्यं यदवयवि तत्त्वम् इत्यत्र अभिप्रेतम्। किन्नाम अन्त्यावयवित्वम् इति चेत् किं अनारंभकत्वे सति अवयवित्वम्। नाम अवयव्यन्तर अनारंभकत्वे सति अवयवित्वम् इति अत्र वक्तव्यं भवति। किं द्रव्य अनारंभकत्वे सति द्रव्य अनारंभकत्वे सति अवयवित्वम् इदमेव अन्त्यावयवित्वम्। द्रव्य अनारंभकत्वं नाम इदानीं पश्यन्तु हस्तस्यापि पुनः अवयवाः सन्ति वा न वा? अङ्गुल्यादयः अङ्गुलयः अवयवाः। तर्हि अङ्गुलीन् हस्तस्य किमस्ति इदानीं? शरीररूप द्रव्य आरम्भकत्वमप्यस्ति हस्तस्य। द्रव्य अनारंभकत्वम् इदं लक्षण इदं तत्र निवेशितमस्ति अन्त्यत्वम्। अन्त्यत्वे द्रव्य अनारंभकत्वे सति अवयवित्वं नाम हस्तोऽप्यवयवी
अंगुलयः सन्ति इति किमर्थं मया उक्तम् इत्युक्तौ हस्तस्यापि अवयवाः सन्ति तर्हि अयमप्यवयवी भवति। तर्हि अवयवित्वम् अस्ति हस्ते किन्तु अन्त्यावयवित्वं नास्ति। किमर्थं तत्र अस्य अवयवित्वेपि अयम् अवयवी अवयव्यन्तरं प्रति कारणं भवति। अवयवत्वेन शरीरात्मक अवयविनं प्रति अवयवत्वेन अयम् इदमपि हस्तः अपि कारणं भवति इत्यतः तस्य द्रव्य आरम्भकत्वमप्यस्ति अवयवित्वमप्यस्ति। अतः द्रव्य अनारम्भकत्वे सति इति अत्र विशेषणम् अपेक्षते। अतः तदेव तेन पादादीनाम् अवच्छेदकत्वेपि तत्र नातिव्याप्तिः। अतः न अवयवेष्वतिव्याप्तिः स्यात् शरीरलक्षणस्य तद्वारणार्थम् अन्त्यावयवित्वे सति इति विशेषणं देयम्। अन्त्यावयवित्वं च द्रव्यानारम्भकत्वे सति अवयवित्वम् इति ज्ञातव्यम्। तावत् जातम्। इदानीं शरीरत्वं जातिर्वा न वा इति भवति शङ्का। बहुषु शरीरेषु विद्यमानः अनुगतः एकः धर्मः खलु शरीरत्वम्। अतः शरीरत्वं जातिः खलु इति भाति। किन्तु अत्र शरीरत्वं न जातिः। किमर्थं जातिबाधकानां परिचयः पूर्वं जातः। तत्र साङ्कर्यम् इति कश्चन दोषः उक्तः। सः अत्र किम् अनुसन्धेयः। शरीरत्वं न जातिः पृथिवीत्वादिना साङ्कर्यात्। साङ्कर्यान्नाम किं परस्परात्यन्ताभावसमानाधिकरणयोर्धर्मयोरेकत्र समानिवेशः इति समावेशः इति। तर्हि यत्र शरीरत्वं नास्ति पार्थिवविषयेषु मृत्पाषाणादिषु अथवा इन्द्रियं स्वीकुर्मः पार्थिवेन्द्रिये पृथिवीत्वमस्ति। यत्र पृथिवीत्वं नास्ति जलीय इन्द्रिये रसनेन्द्रिये तत्र जलीय शरीरे तत्र शरीरत्वमस्ति। उभयोः धर्मयोः पृथिवीत्व जलत्व किं शरीरत्वयोः एकत्र पार्थिव शरीरे समावेशात् किं भवति शरीरत्वस्य साङ्कर्यदोषः। तेन शरीरत्वं न जातिः इति वक्तुं शक्यते। इत्यतः शरीरत्वं न जातिः पृथिवीत्वादिना साङ्कर्यात् एवमेवेन्द्रियत्वं तथा इन्द्रियत्वमपि इन्द्रियत्वं न जातिरित्याशयेनाः। तर्हि जातं शरीरस्य लक्षणं जातं तद्भोगायतनं सुखदुःखसाक्षात्कारो भोगः। तदुत्तरम् इन्द्रियस्य लक्षणं किमर्थम् उक्तम्? यदि इन्द्रियत्वं जातिः इति भवितुमर्हति चेत् पुनः इन्द्रियस्य लक्षणत्वाभिधानम् अनपेक्षितम्। किन्तु इन्द्रियत्वं किं कीदृशमिति पुनः तस्य निर्वचनं किमर्थं दत्तमित्युक्तौ इन्द्रियत्वमपि शरीरत्वम् इव न जातिः पृथिवीत्वादिना साङ्कर्यात्। पृथिवीत्वाभाववति जलीय इन्द्रिये रसनादिरूपे रसनायाम् इन्द्रियत्वमस्ति। इन्द्रियत्वाभाववति पृथिवी विषये पार्थिव विषये पृथिवीत्वमस्ति। तयोरुभयोरेकत्र पार्थिवेन्द्रिये समावेशात् तत्र इन्द्रियत्वमपि न जातिः। तर्हि इन्द्रियत्वं नाम किम्? इन्द्रियस्य लक्षणं किम् इति चेदुच्यते शब्देतरोद्भूतविशेषगुणानाश्रयत्वेऽस्ति ज्ञानकारणमनस्संयोगाश्रयत्वम् इति। अत्र इदानीं लक्षणमागतं खलु। तर्हि तस्य सार्थक्यम् इतः परम् उच्यते। किमिति? शब्देतरोद्भूत विशेषगुण अनाश्रयत्वेऽस्ति ज्ञानकारण मनस्संयोगाश्रयत्वम् इति दलद्वये खडितम् इदं लक्षणम्। अत्र यदि ज्ञानकारण मनस्संयोगाश्रयत्वमात्रम् इन्द्रियस्य लक्षणम् इत्युच्यते तदा आत्मादावतिव्याप्तिः आत्मादौ अतिव्याप्तिवारणाय सत्यन्तं नाम शब्देतरोद्भूत विशेषगुण अनाश्रयत्वे सति इति विशेषणं यदि न दीयते केवलं ज्ञानकारण मनस्संयोगाश्रयत्वम् इत्येव इन्द्रियस्य लक्षणम् उच्यते तदा कुत्रातिव्याप्तिः आत्मादौ अतिव्याप्तिः। किमर्थं? ज्ञानसामान्यं प्रति आत्ममनस्संयोगस्य कारणत्वम् उक्तम्। अतः संयोगः द्विनिष्ठः। अतः ज्ञानकारणीभूतः संयोगः मनस्संयोगः आत्ममनस्संयोगः। तादृश संयोगाश्रयत्वं यथा वा मनसि तथैव आत्मनि इत्यतः आत्मन्यपि अस्ति इत्यतः आत्मनि अतिव्याप्तिः। अतः
शब्देतर उद्भूत विशेषगुण अनाश्रयत्वम् इति लक्षणे विशेषणं दीयते। इदानीम् आत्मनि शब्देतर विशेषगुणाः नाम ज्ञानादयः, ज्ञानसुखदुःख इच्छादयः, ते तु आत्मनि विद्यन्ते इत्यतः शब्देतर उद्भूत विशेषगुण आश्रयत्वमेव आत्मनि अस्ति, न तु तदनाश्रयत्वम् इत्यतः नातिव्याप्तिः इति अतिव्याप्तिः वार्यते। तदेव उच्यते आत्मादावतिव्याप्तिवारणाय सत्यन्तं जातम्। इदानीं तत्र पुनः शब्देतर उद्भूत विशेष गुण अनाश्रयत्वम् इति अस्ति। तर्हि गुणे अथवा विशेषगुणेषु शब्देतरत्वम् उद्भूतत्वम् विशेषत्वम् गुणत्वम् इति एतावन्तः नाम गुणे अथवा एवं वक्तुं शक्यते। गुणे शब्देतरत्वम् उद्भूतत्वम् विशेषत्वम् इति विशेषणानि सन्ति। प्रत्येकस्यापि सार्थक्यम् उच्यते। इदानीं शब्देतरत्वस्य अनुपादाने उद्भूत विशेषगुण अनाश्रयत्वम् अनाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इति निवेश्यते चेत् श्रोत्रेन्द्रिये अव्याप्तिः इदम् इन्द्रियलक्षणं खलु, अतः श्रोत्रेन्द्रियमपि अत्र लक्षणघटकं नाम लक्ष्यतावच्छेदक आक्रान्तं लक्ष्यमेव भवति। किन्तु श्रोत्रेन्द्रियं नाम किं? कर्णशुष्कुल्यवच्छिन्नन्नभश्रोत्रम्। श्रोत्रेन्द्रिये उद्भूत विशेषगुणः नाम शब्दः, उद्भूत विशेषगुणः शब्दात्मकः अस्ति इत्यतः तत्र उद्भूत विशेषगुण अनाश्रयत्वम् इति वक्तुं नैव शक्यते। अतः किं भवति? केवलम् उद्भूत विशेषगुण अनाश्रयत्वे स्थित ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्युच्यते चेत् श्रोत्रेन्द्रिये अव्याप्तिः, अतः शब्देतरत्वम् इति विशेषगुणे विशेषणं दत्तम्। तर्हि शब्देतरात् शब्देतरः अथवा शब्देतरः यः उद्भूत विशेषगुणः इति अर्थो लभ्यते। शब्देतरः गुणः विशेषगुणः शब्दः न भवितुमर्हति खलु। तदनाश्रयत्वं नाम उद्भूत विशेषगुण शब्दात्मकोद्भूत विशेषगुणाश्रये श्रोत्रेन्द्रिये न अव्याप्तिः जाता। चक्षुरादौ विशेषगुणस्य अनुद्भूतरूपादेः सत्त्वेन अव्याप्तिवारणा योद्भूतेति। यदि उद्भूतत्वमिति विशेषगुणे न दत्तं विशेषणं, तर्हि शब्देतर विशेषगुणानाश्रयत्वम् इति लक्षणं पर्यवस्यते। शब्देतर विशेषगुण अनाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्युच्यते चेत् चक्षुरादि इन्द्रियेषु श्रोत्रातिरिक्तेषु इन्द्रियेषु अव्याप्तिः। किमर्थं? मया पूर्वस्मिन् पाठे उक्तं तत्र अनुद्भूताः विशेषगुणाः तत्तदिन्द्रियग्राह्याः ये विशेषगुणाः ते अनुद्भूताः सन्तः तत्तदिन्द्रियेषु विद्यन्ते इति प्रमेयमस्ति। अतः तत्रापि विशेषगुणः विद्यते एव। तदेव उच्यते चक्षुरादौ विशेषगुणस्य अनुद्भूतरूपादेः विशेषगुणस्य अनुद्भूतरूपं चक्षुरेन्द्रिये अस्ति, अनुद्भूतरसः रसनेन्द्रिये अस्ति, अनुद्भूतस्पर्शः त्वगिन्द्रिये अस्ति। एते सर्वेपि अनुद्भूताः विशेषगुणाः। तर्हि शब्देतराश्च, अतः शब्देतरे च, अतः शब्देतर विशेषगुण अनाश्रयत्वम् इत्युक्तौ शब्देतर विशेषगुण आश्रयत्वमेव अस्ति इन्द्रियेषु श्रोत्रातिरिक्तेषु इत्यतः चक्षुरादिषु इन्द्रियेषु अव्याप्तिः इत्यतः तद्वारणार्थम् उद्भूतत्वम् इति विशेषणं दत्तम्। चक्षुरादौ विशेषगुणस्य अनुद्भूतरूपादेः सत्त्वेन अव्याप्तिवारणायोद्भूतेति जातम्। उद्भूतत्वस्यापि सार्थक्यं संजातम्। अनन्तरम् अत्र उद्भूतत्वं नाम किम् इति कश्चन प्रासङ्गिकः विचारः क्रियते। अत्र उद्भूतत्वं नाम किम्? सा जातिविषये नाम नाना वा प्रत्यय एकमेव वा? सर्वेषु विशेषगुणेषु विद्यमानम् उद्भूतत्वम् एकमेव वा न तु अथवा नाना वा? नाम प्रत्येकस्मिन्नपि गुणे विद्यमानः विशेषगुणे विद्यमानः उद्भूतत्वम् एकं वा अनेकं वा नाम नाना वा
इति तत्र विचारः। उद्भूतत्वं न जातिः शुक्लत्वादिना साङ्कर्यात्। एकः इत्यस्य कः आशयः? जातिः इति आशयः। जातिर्भवितुमर्हति वा इत्युक्तौ न। किमर्थं? शुक्लत्वादिना साङ्कर्यात्। उद्भूतरूपं, रूपं कतिविधं? सप्तविधमस्ति। सप्तविधान्यपि रूपाणि उद्भूतानि अनुद्भूतानि इति भवितुमर्हन्ति। तर्हि शुक्लत्वम् इदं यदस्ति, शुक्लत्वं यत्र अस्ति उद्भूत अथवा उद्भूतशुक्लरूपम् अनुद्भूतशुक्लरूपम् इति भवति। तर्हि अनुद्भूतशुक्लरूपे उद्भूतत्वं नास्ति। एवम् अनुद्भूत नीलरूपे उद्भूतत्वं नास्ति। तथा च किं भवति? शुक्लत्वाभाववती अनुद्भूत शुक्लत्वाभाववती अनुद्भूत अथवा उद्भूत नीले उद्भूतत्वमस्ति। उद्भूतत्वाभाववती अनुद्भूत शुक्ले शुक्लत्वमस्ति। तयोरुभयोः एकत्र कुत्र उद्भूत शुक्ले समावेशात् उद्भूतत्वस्य जातित्वं न संभवति। सांकर्य दोषस्य अत्र सत्वात् इति उच्यते। अतः उद्भूतत्वं न जातिः शुक्लत्वादिना सांकर्यात्। तर्हि शुक्लत्वादिकं न च शुक्लत्वादि व्याप्यं नाना एव उद्भूतत्वम् इति वाच्यम्। तर्हि पुनः अत्र कश्चन क्लेशः। इतोपि किञ्चित् गाढता इदानीं वर्धते ग्रन्थस्य। इदानीं किञ्चिदिव किमर्थमिदं सर्वम् अत्र आगच्छति इति किञ्चिदिव भाति, किन्तु अयं प्रमेयविषयः अस्ति। अतः कश्चन क्लेशः अनुभूयते एव अवगन्तुं, तथापि यत्नः विधेयः। तर्हि आशंका भवति, भवतु जातिर्मास्तु नाना एव उद्भूतत्वमिति स्वीक्रियते। यदि नाना एव उद्भूतत्वमिति स्वीक्रियते चेत् कः दोषः इत्युक्तौ उद्भूतत्वं न जातिः। जातिर्भवति चेत् एका। किमर्थं? नित्यमेकम् अनेकानुगतं सामान्यं। जातिः एका एव भवति, अनेकेषु विद्यमाना अनुगततया। इदानीं तन्न संगच्छते सांकर्यरूपदोषस्य सत्वात् जातिबाधकस्य सत्वात् तत्र सः उद्भूतत्वं जातिर्न भवितुमर्हति इति निश्चितं। तर्हि नाना भवतु। शुक्ले विद्यमानम् उद्भूतत्वम् अन्यादृशं, नीलरूपे विद्यमानम् उद्भूतत्वम् अन्यादृशम् इति चेत्, तथा चेत् अन्यः कश्चन क्लेशः भवति। एकः अनुगतः कार्यकारणभावः उच्यते चाक्षुषसामान्यं प्रति, नाम चाक्षुषप्रत्यक्षं प्रति उद्भूतरूपं कारणं। नाम यस्मिन् उद्भूतरूपं विद्यते तस्यैव चाक्षुषप्रत्यक्षं भवति। मया पूर्वमपि उक्तमासीत्, इंद्रिये चक्षुरिन्द्रिये उद्भूतरूपं नास्ति इत्यत एव चक्षुरिन्द्रियम् इंद्रियेण ज्ञातुं नैव शक्यते। किन्तु घटादिकं कुतो ज्ञायते? तत्र उद्भूतरूपम् अस्ति इत्यतः। तथा च चाक्षुषप्रत्यक्षे किमपेक्षते इत्युक्तौ यः विषयः चक्षुषा गृह्यते अथवा यस्य विषयस्य चाक्षुषप्रत्यक्षं भवति तस्मिन् विषये उद्भूतरूपं समवायसम्बन्धेन भवेत्। एवमेव महत्त्वपरिमाणं भवेत्, आलोकसंयोगः भवेत् इत्येवं रूपेण तत्र कारणसामग्र्याम् एते सर्वेऽप्यन्तर्भवन्ति। तर्हि कार्यकारणभावश्च कथमस्ति? सामान्यः अस्ति। किमिति? चाक्षुषसामान्यं प्रति उद्भूतरूपं समवायसम्बन्धेन कारणम्। इदानीं यदि उद्भूतत्वं नाम धर्मः नाना चेत् तर्हि एवं रूपेण अनुगतरूपेण वक्तुं नैव शक्यते। किमर्थं? सः धर्मः नाना नास्ति इति उद्भूतरूपम् इति न सम्भवति। किमर्थं? नीलरूपे विद्यमानम् उद्भूतत्वम् अन्यत्, पीतरूपे विद्यमानम् उद्भूतत्वम् अन्यत् इति उक्तं चेत् तर्हि नाना भवति। तर्हि उद्भूतरूपम् इत्येव वक्तुं नैव शक्यते। उद्भूतनिरूपम् उद्भूतपीतरूपम् इत्येवं रूपेण वक्तव्यम् आसीत्। तर्हि उद्भूतरूपाणि इति वा किमपि तथा वक्तव्यं स्यात्, किन्तु तथा नास्ति। प्रामाणिकप्रयोगस्तु कथमस्ति इत्युक्तौ उद्भूतरूपं कारणं चाक्षुषसामान्यं प्रति इति। अतः किं क्रियते? अनुद्भूतत्वं नाम अनुद्भूतत्वमेव नाना इति स्वीक्रियते, तदभावः एव उद्भूतत्वम् इति उच्यते। अनुद्भूतत्वमेव नाना, उद्भूतत्वम् अनुद्भूतत्वम् इति खलु द्वेधा विद्यते रूपस्य विषये।
तर्हि अनुद्भूतत्वमेव नाना इति स्वीक्रियते तदभावः एव उद्भूतत्वं यथा वा अंधकारः नाम अतिरिक्तं वा न वा इत्युक्तौ अतिरिक्तम् इति स्वीक्रियते कश्चन क्लेशः अस्ति यत् किमुच्यते तेजोभावरूपमेव इति तद्वदेव प्रकृतेऽपि अनुद्भूतत्वं नाम एव नाना एव स्वीक्रियते उद्भूतत्वं नाम किं तदभावः अभावरूपत्वे तदानीं तस्य अन्तर्भावः उद्भूतत्वस्य तर्हि तत्र यथा सति किं भवति उद्भूतरूपम् इति वक्तुं शक्यते अनुद्भूतरूप अतिरिक्तमेव रूपं तत्र कारणं भवति इत्यर्थे पर्यवसितं भवति तत् यथा च चाक्षुषादौ उद्भूतरूपत्वादिना कारणत्व अनुपपत्तेः उद्भूतत्वं नाना इति वक्तुं नैव शक्यते इत्यर्थः किन्तु शुक्लत्वादिव्याप्यम् अनुद्भूतत्वं नाना तदभावकूटवत्वम् उद्भूतत्वं तच्च संयोगादावपि तथा च शब्देतर उद्भूत गुणं संयोगमादाय असंभववारणाय विशेषेति तर्हि इदानीं विशेषस्य विशेषत्वम् इति तस्यापि सार्थक्यम् उक्तम् किमिति शब्देतर उद्भूत गुण अनाश्रयत्वे सति इति यदा उच्यते तदा किं भवति संयोगादिष्वपि उद्भूतत्वं नाम अस्ति किमर्थम् उद्भूतत्वं नाम किम् इदानीम् अनुद्भूतत्व अभावकूटः एव उद्भूतत्वम् तर्हि उद्भूतत्वम् इति किञ्चित् एकम् इति इदानीम् आगतमस्ति उद्भूतत्वस्य अनुपादाने किं भवति इत्युक्तौ अनुद्भूत विशेषगुणः एव चक्षुरादीन्द्रियेषु अस्ति इत्यतः अव्याप्तिः तद्वारणार्थम् उद्भूतत्वम् अभावकु अनुद्भूतत्व अभावकूटरूपम् उद्भूतत्वं तत्र अपेक्षते इत्यागतम् तदुत्तरं विशेषत्वं किमर्थं गुणे निवेशनीयम् शब्देतर उद्भूत गुणानाश्रयत्वे सति ज्ञान कारण मनस्संयोगाश्रयत्वम् इत्येतावदेव लक्षणम् उच्यते चेत् कः क्लेशः इत्युक्तौ इदानीम् उद्भूत गुणः इति भवति तर्हि सामान्य गुणो वा भवतु विशेष गुणः वा भवतु स्वीकर्तुं शक्यते सामान्य गुणस्य संयोगादेर्ग्रहणे किं भवति संयोगादिः नवद्रव्यवृत्तिरस्ति तर्हि संयोग अनाश्रयत्वे सति इत्युच्यते चेत् असम्भवः एव यत्किंचिदपि वा भवतु द्रव्यं संयोग अनाश्रयः इति वक्तुं नैव शक्यते इत्यतः असंभवरूपो दोषः अतः विशेषत्वम् इति गुणे तस्यापि विशेषणं विशेषत्वमित्यपि विशेषणं देयं तर्हि एतावता शब्देतरत्वस्य उद्भूतत्वस्य विशेषत्वस्य च सार्थक्यम् उक्तं भवति प्रसंगवशात् उद्भूतत्वं नाम किमपि अत्र निष्कृष्टं विचारितमस्ति इति ज्ञायते असंभववारणाय विशेषेति जातम् इदानीं विशेषणदलस्य सार्थक्यमुक्तं विशेषणदले नाम प्रथमदले विद्यमानानां पुनः अवान्तरविशेषाणामपि पुनः सार्थक्यमुक्तं भवति इदानीं विशेष्यदलं प्रत्यागच्छति ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्यस्य अनुपादाने का गतिः कुत्राति व्याप्तिः इति चेत् कालादावति व्याप्तिवारणाय विशेष्यदलं किमर्थं कालादौ विशेषगुणः एकोऽपि नास्ति काले दिशिवा विशेषगुणः एकोऽपि नास्ति एकः अपि विशेषगुणः तत्र नास्ति मनसि अपि तर्हि किं भवति तत्र शब्देतर उद्भूत विशेषगुण अनाश्रयत्वं विशेषगुणाश्रयत्व अभाववत्वम् इदं कालादौ अस्ति इत्यतः कालादौ अतिव्याप्तिः इन्द्रियलक्षणस्य अतः ज्ञानकारण मनस्संयोगाश्रयत्वं ज्ञानकारण मनस्संयोगाश्रयत्वं काले नास्ति इत्यतः अतिव्याप्तिर्वार्यते इदानीम् अतः विशेष्यदलस्य निवेशः पुनः मनस्संयोगः इत्यस्ति खलु तत्र अत्रापि इदानीं विशेष्यदलस्य समग्रस्य सार्थक्यम् उक्त्वा पुनः विशेष्यदले विद्यमानानां विशेषणानां पुनः प्रत्येकस्य पुनः सार्थक्यम् उच्यते ज्ञानकारणत्वं मनस्संयोगः इत्यस्ति खलु संयोगे मनः प्रतियोगिकत्वं किमर्थम् एवमेव ज्ञानकारणत्वम् इति किमर्थम् इदानीं ज्ञानकारणत्वम् इति निर्वेश्यते मनस्संयोगाश्रयत्वम् इत्येतावन्मात्रं निवेश्यते शब्देतरोद्भूत विशेषगुणानाश्रयत्वे सति मनस्संयोगाश्रयत्वम् इत्येतावन्मात्रोक्तौ पुनः कालेव अतिव्याप्तिः किमर्थं कालः विभुपदार्थः विभुत्वं नाम किं सर्वमूर्तद्रव्यसंयोगित्वं न मूर्तत्वं नाम किं
क्रियावत्वं तर्हि मनः मूर्तं वा न वा मूर्तं तर्हि मनस्संयोगः अस्ति वा न वा विभुपदार्थे अस्ति सर्वमूर्तद्रव्य संयोग्यत्वं खलु संयोगवत्वं तर्हि मनस्संयोग आश्रयत्वम् इदं पुनः आगतं काले काले कश्चिदपि एकः अपि विशेषगुणः नास्ति इत्यतः शब्देतरोद्भूतविशेषगुण अनाश्रयत्वम् इति इदमुप्यस्ति इत्यतः काले पुनः तत्रैव अतिव्याप्तिः स्यात् तत्रैव अतिव्याप्तिः इत्यतः तद्वारणाय ज्ञानकारणत्वम् इति मनस्संयोगे विशेषणं दीयते तत्र विद्यमानः मनस्संयोगः न हि ज्ञानकारणीभूतः इत्यतः नातिव्याप्तिः केवलं तस्य विभुत्वसम्पादकः एव सः संयोगः अस्ति न तु ज्ञानकारणम् जातम् इदानीं मनः पदं किमर्थं मनस्त्वं मनः प्रतियोगिकत्वं संयोगे मनः प्रतियोगिकत्वम् अथवा मनस्त्वं मनस्सम्बन्धित्वम् इदानीम् इदं न निवेश्यते तर्हि ज्ञानकारणसंयोगाश्रयत्वम् इत्येतावन्मात्रोक्तौ कः क्लेशः शब्देतरोद्भूतविशेषगुण अनाश्रयत्वे अस्ति ज्ञानकारणसंयोगाश्रयत्वम् इत्येतावन्मात्रोक्तौ कः क्लेशः इत्युक्तौ प्राचीनानां मते नाम प्राचीनमते नवीनमते इति अत्र उभयथापि सार्थक्यम् उच्यते प्राचीनानां मते इन्द्रिय विषयसंयोगस्य इव इन्द्रिय विषयसंयोगः अपि कारणं खलु प्रत्यक्षं प्रति आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन ततः प्रत्यक्षम् इति खलु तर्हि इन्द्रिय अर्थसन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यभिचारव्यवसायात्मकं प्रत्यक्षम् इत्युच्यते तर्हि प्रत्यक्षं प्रति इन्द्रिय अर्थसंयोगः अथवा इन्द्रिय विषयसंयोगः अपेक्षते इत्युच्यते यथा वा इन्द्रिय विषयसंयोगः कारणं तद्वत् इन्द्रिय अवयवस्य विषयेण सह संयोगोऽपि कारणम् इन्द्रियमप्यवयवी खलु तः इन्द्रियस्य यः अवयवः तस्यापि विषयेण सह संयोगः कारणमिति तेषां मतमस्ति इदानीं पश्यन्तु ज्ञानकारण संयोगः नाम इन्द्रियावयव विषय संयोगः तदाश्रयत्वम् इन्द्रिय अवयवे अस्ति इत्यतः इन्द्रिय लक्षणस्य इन्द्रिय अवयवे अतिव्याप्तिः केषां मते प्राचीनानां मते प्राचीनमते विषय इन्द्रिय अवयव संयोगस्य विषयेन्द्रियावयव संयोगस्य विषयस्य इन्द्रिय अवयवेन सह विद्यमानस्य संयोगस्य प्रत्यक्ष कारणतया तदाश्रयस्य इन्द्रिय अवयवस्य वारणाय मनःपदम् इति अत्र अनुसन्धेयः अस्ति इन्द्रिय अवयवस्य वारणाय नाम इन्द्रिय अवयवे अतिव्याप्ति वारणाय मनःपदम् तर्हि ज्ञानकारण संयोगः नाम यः कश्चित् संयोगो न किन्तु मनस्संयोगः इति यदा उच्यते तदा इन्द्रियावयव विषय संयोगः इति तस्य परित्यागः कर्तुं शक्यते इत्यतः अतः मनःपदमिति प्राचीनानां मते नवीनानां मते कालादौ रूपाभाव प्रत्यक्षे इदं किञ्चित् नवीनानां मते अन्यथा एव सार्थक्यम् उच्यते काले रूपम् अस्ति वा काले रूपम् अस्ति वा इत्युक्तौ काले रूपं नास्ति इदानीम् अभाव प्रत्यक्षे कः संयोगः कः सन्निकर्षः कारणम् अभाव प्रत्यक्षे कीदृश सन्निकर्षस्य कारणत्वमस्ति विशेषण विशेषभाव सन्निकर्षः विशेषण विशेष तर्हि इदानीं काले रूपं नास्ति इति अभाव प्रत्यक्षं खलु तत्र कीदृश सन्निकर्षस्य कारणत्वम् इन्द्रिय संयुक्त विशेषणता इति अस्य संयोगस्य सन्निकर्षस्य कारणत्वम् अस्ति एवं खलु तत्र काले रूपं नास्ति इत्यत्र तर्हि किमपेक्षते इन्द्रिय संयुक्तः कालः तत् विशेषणता इति तत्र कारणम् इति वक्तव्यम् इदानीं ज्ञानकारण संयोगः नाम काले रूपं नास्ति ज्ञानशब्देन कीदृशं ज्ञानं स्वीक्रियते काले रूपं नास्ति इति ज्ञान इति प्रत्यक्षं स्वीक्रियते तादृश प्रत्यक्ष कारणीभूतः संयोगः नाम सन्निकर्ष घटकः संयोगः प्रकृते स्वीक्रियते इंद्रिय संयुक्त विशेषणता इति सन्निकर्ष घटकीभूत संयोगः स्वीक्रियते तथा च
इन्द्रिय संयोगः स्वीक्रियते तत्र कालेन सह। तथा च तादृश संयोगः ज्ञानकारणीभूतः। कीदृश ज्ञानकारणीभूतः? काले रूपं नास्ति इति ज्ञान प्रत्यक्ष कारणीभूत संयोगः। तदाश्रयत्वं कुत्र? काले इत्यतः काले पुनः अतिव्याप्तिः। तद्वारणार्थं मनःपदं निवेश्यते, नाम मनःप्रतियोगिकत्वं निवेशनीयम् इति नवीनानां मते इदं सार्थक्यमस्ति। कालादौ नवीनमते कालादौ रूपाभाव प्रत्यक्षे सन्निकर्ष घटकतया कारणीभूत चक्षुसंयोगाश्रयस्य कालादेश्च वारणाय मनःपदं जातम्। इदानीम् आशंका, भोः सम्यक् एतावत्पर्यन्तं विशेषणदलस्य सार्थक्यं, विशेषणदलस्य अंतर्गततया यानि विशेषणानि तेषामपि सार्थक्यमुक्तं, तदुत्तरं विशेष्यदलस्य सार्थक्यं, तद्घटकीभूतानां विशेषणानामपि सार्थक्यमुक्तम्। इदानीं पुनः आदौ किञ्चित् आगच्छति। आत्मादौ खलु अतिव्याप्तिवारणाय सत्यन्तम् इति दत्तम्। आत्मादौ अतिव्याप्तिवारणाय शब्देतरोद्भूत विशेषगुण अनाश्रयत्वे सति इति खलु विशेषणं दत्तम्। आत्मनि अतिव्याप्तिवारणाय आत्मभिन्नत्वे सति इति निवेश्यते चेत् अलं खलु। आत्मनि खलु अतिव्याप्तिः, तद्वारणाय शब्देतरोद्भूत विशेषगुण अनाश्रयत्वे इति गुरुदलं दत्त्वा तत्र पुनः एकैकस्यापि पुनः सार्थक्यम् इति इदं किमर्थम्? एतावान् गुरुतरः प्रयासः किमर्थं क्रियते? आत्मन् यदि व्याप्तिश्चेत् आत्मभिन्नत्वे सति, आत्मभिन्नत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इति उच्यते चेदेव आत्मन् यदि व्याप्तिर्वार्यते। तर्हि आत्मन् यदि व्याप्तिवारणार्थम् एतावत् गुरुदलस्य एतावतः गुरुदलस्य किमर्थं निवेशनं क्रियते इति चेत्, यदि आत्मान्यत्वे सति इति निवेश्यते तदेव उच्यते। न च आत्मान्यत्वे सति इत्यनेनैव आत्मनि व्यभिचारवारण संभवे किं गुरुदर शब्देतरोद्भूत विशेषगुणे इत्यादि विशेषणेनेति वाच्यं। तथा सति चर्म मनस्संयोगस्य ज्ञानमात्रं प्रति हेतुत्वात् तत्रादिव्याप्तेरित्यलं स्तरेण। तर्हि तत्र त्वचो योगो मनसा ज्ञानकारणम् इति मुक्तावल्यां किञ्चित् उच्यते। नाम ज्ञानसामान्यं प्रति चर्म मनस्संयोगोऽपि कारणम् इति अस्ति। इदानीम् एतावत्पर्यन्तं ज्ञायते चेत् चर्म मनस्संयोगोऽपि ज्ञानसामान्यं प्रति कारणं। यथा वा आत्ममनस्संयोगः तद्वत् चर्म मनस्संयोगः। त्वचो योगो मनसा ज्ञानकारणम् इति कारिकावली तत्र प्रमाणमिति स्वीकर्तुं शक्यते। तत्र विचारः विस्तृतः विद्यते, ज्ञायते एव अग्रे यदा तत् पठ्यते। तर्हि चर्ममनस्संयोगमादाय चर्मण्यदिव्याप्तिः स्यात् तद्वारणाय आत्मान्यत्वे सति इत्येतावता नैव वारणं संभवति। अतः गुरुतरस्य शब्देतरोद्भूत विशेषगुण अनाश्रयत्वरूपस्य दलस्य निवेशनं कर्तव्यमेव इति निश्चीयते। तथा च अंततो गत्वा शब्देतरोद्भूत विशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इन्द्रियत्वम् इति पर्यवसितम्। मया ज्ञायते प्रायः अत्र बहवः विषयाः तथा नैव गृहीताः स्युः भवतु, तथापि पौनःपुन्येन पठनेन अवश्यं ज्ञायते एव। तर्हि अत्रैव स्थापयिष्यामि।